श्री स्वामी समर्थ श्री स्वामी समर्थांचा हा ऐक्य मंत्र अतिशय प्रभावशाली असून याच्या नित्य पठणाने घरातील वादविवाद कमी होतात तसेच शत्रू सुद्धा मित्रत्वाने राहतो यम वैदिक मंत्र दृश्य इत्यवोचन् यं वैश्रवाभिष्णुहिति स्तुवन्ती बुद्धस्तथार्हम् निति बौद्ध जैना सश्री अकालेति च सिक्खसन्तः शास्तेति केचित् कतिचित् कुमारः स्वामी यं प्रार्थयन्ते जगरीषितारम् स एक एव प्रभुरद्वितीयः यम् वैदिका मन्द्रदृश पुराणाः इन्द्रम् यमम् मातरीश्वारबाहुः वेदान्तिरो निर्वचनीयमेकम् यम् ब्रह्म शब्देन विनिर्दिशन्ति शैवायमीशम् शिव इत्यवोचन् यं वैश्रवाभिष्णुरिति स्तुवन्ती बुद्धस्तथार्हम् निति बौद्ध जैरा स अकालेति च सिक्खसन्तः शास्तेति केचित् कतिचित् कुमारः स्वामी प्रार्थयन्ते जगरीषितारम् स एक एव प्रभुरद्वितीयः वैदिका वैदिकामन्द्रदृश पुराणाः इन्द्रं यमम् मातरीश्वारबाहुः वेदान्तिरो निर्वचनीयमेकम् यम् ब्रह्म शब्देन विनिर्दि शैवायमीशम् शिव इत्यवोचन् यं वैश्वा विष्णुरिति स्तुवन्ती बुद्धस्तथार्हम् निधिबौ जैना स श्री अकारेति च सिक्खसन्तः शास्तेति केचित् कतिचित् कुमारः यम् प्रार्थयन्ते जगरीषितारम् स एक एव प्रभुरद्वितीयः यम् वैदिकामन्द्रदृश पुराणाः इन्द्रम् यमम् मातरिश्वालबाहुः वेदान्तिरो निर्वचनीयमेकम् यम् ब्रह्मशब्देन निर्दिशन्ति शैवायमीशम् शिव इत्यवोचन् यं वैश्वा विष्णुरिति स्तुवन्ती बुद्धस्तथार्हम् निति बौद्धैनाः स श्री अकारेति च सिक्खसन्तः शास्तेति केचित् कतिचित् कुमारः स्वामीति मातेति पितेति भक्त्याः यम् यं प्रार्थयन्ते जगरीषितारम् स एक एव प्रभुरद्वितीयः यं वैदिका मन्द्रदृश पुराणा इन्द्रम् यमम् मातरिश्वानबाहुः वेदान्तिनो निर्वचनी शब्देन विनिर्दिशन्ति शैवायमीशम् शिव इत्यवोचन् यं वैश्वाभिश्रुरिति स्तुवन्ती बुद्धस्तथार्हम् निति बौद्ध जैना स श्री अकालेति च सिक्ख सन्तः शास्तेति केचित् कतिचित् कुमारः स्वामीति मातेति पितेति भक्त्या यम् प्रार्थयन्ते जगरीषितारम् स एक एव प्रभुरद्वितीयः यं वैदिकामन्द्रदृशपुराणाः इन्द्रम् यमम् मातरीश्वरबाहुः यम् ब्रह्म शब्देन विनिर्दिशन्ति शैवायमीशम् शिव इत्यवोचन् यम् बुद्धस्तथार्हं विष्णुरिति स्तुवन्ती बुद्धस्तथार्हम् निति बौद्ध च सिक्खसन्तः स्तेति केचित् कतिचित्कुमारः स्वामीति मातेति पितेति भक्त्याह यम् यं प्रार्थयन्ते जगरीषितारम् स एक एव प्रभुरद्वितीयः यम् वैदिकामन्द्रदृश यम् ब्रह्म शब्देन शैवायमीशं शैवायमीशम् शिव इत्यवोचन् यम् वै श्रवाभिश्रुरिति स्तुवन्ती बुद्धस्तथार्हम् निति बौद्ध जैना स च शास्तेति केचित् कतिचित् कुमारः स्वामीति मातेति पितेति भक्त्याः यम् यं प्रार्थयन्ते जगदीशितारम् स एक एव प्रभुरद्वितीयः यम् वैदिकामन्द्रदृश यम् या ब्रह्म शब्देन विनिर्दिशन्ति शैवायमीशम् शिव इत्यवोचन् यम् वै श्रवाभिष्णुरिति स्तुवन्ती बुद्धस्तथार्हम् निति बौद्ध जैनाः स अकालेति च सिक्ख शास्तेति केचित् कतिचित्कुमारः स्वामीति मातेति पितेति भक्त्याः यम् यं प्रार्थयन्ते जगदीषितारम् स एक एव प्रभुरद्वितीयः यं पुराणाः इन्द्रं यमम् मातरिश्वानवा यम् ब्रह्म शब्देन शैवायमीशं शैवायमीशम् शिव इत्यवोचन् यम् वैश्वा विष्णुरिति स्तुवन्ती बुद्धस्तथार्हम् जैनाः अकालेति च सिक्खसन्तः शास्तेति केचित् कतिचित् कुमारः स्वामीति मातेति पितेति भक्त्या यम् यं प्रार्थयन्ते जगदीषितारम् स एक एव प्रभुरद्वितीयः वैदिका वैदिकामन्द्रदृशम् इत्यवोचन् यं वै शवाभिश्रुरिति स्तुवन्ती बुद्धस्तथार्हं निति बौद्ध जैना सश्री अकारेति च सिक्खसन्तः शास्तेति केचित् कतिचित् कुमारः स्वामीति मातेति पितेति भक्त्याः यम् रा pre